नमस्ते प्रियप्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। केरळसर्वकारः भाटकारूपेण सम्पादितम् उदग्रयानं केरळमुख्यमन्त्री श्री वी.डी. सतीशन् महोदयः निजीयार्थम् उपयुक्तवान् इति व्यवहारं कृत्वा विपक्षसङ्घः महत्त्वपूर्णे तात्कालिकघट्टे एव उदग्रयानस्य सेवनं सर्वकारः करोति। श्री वी.डी. सतीशन् महोदयः अनन्तपुरी नगरात् आतुरालयं प्रवेशितं स्वश्वशुरं द्रष्टुमेव सर्वकारवाहनम् अडयत् इति एव व्यवहारः। श्री वी.डी. सतीशन् महोदयः कोच्चिदेश सञ्चारसम्मेलने भागभाक्त्वं कर्तुम् अत्रान्तरे आतुरालयं प्रविष्टं स्वश्वशुरं द्रष्टुं च उदग्रयानम् उपयुक्तवान् इति प्रस्तौति स्म। भूतपूर्वसर्वकारशासनकाले एव प्रतिमासम् 80 लक्षं रूप्यकाणि व्ययीकृत्य उदग्रयानं सम्पादितं स्यात्। अस्य उदग्रयानस्य अवधिः अस्मिन् मासे समाप्तव्यं च भविष्यति। कर्णाटकराज्ये अतीतशुक्रवारात् आरभ्य विद्यालयानां सर्वकलाशालानां च परितः जङ्क् भक्ष्यवस्तूनां निरोधनं कृत्वा विज्ञापनं स्वास्थ्यमन्त्री श्री यू.टी. खादर् निर्णयं कृतवान् अस्ति। जङ्क् भक्ष्यवस्तुषु वसा, शर्करा, लवणानां च वर्धित उपभोगाः भवन्तीति स्वास्थ्यविदग्धसङ्घस्य पठनात् एव ईदृशे निर्णये सर्वकारः सज्जः भवतीति स्वास्थ्यमन्त्री प्रास्तौत्। भक्ष्यसुरक्षाविभागः शिक्षास्थापनेभ्यः अधिकृतेभ्यः एषः निर्णयः कर्शनरीत्या पालनीयः इति निर्देशः च अदात्। यदि लङ्घयति तर्हि भक्ष्यसुरक्षानियममनुसृत्य कठिनं व्यवहारं करिष्यति च। अतीतमासे 34,100 कलालयान् केन्द्रीकृत्य कृतायां कर्शनपरिशोधनायाम् अत्यन्तं गौरवयुक्तानां भक्ष्यवस्तूनां मध्ये वर्धितवसा, शर्करा, लवणानां च सान्निध्यानि अपि निर्णीतवन्तः। धन्यवादः।